ॐ नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्ठाय च नमो मीडुष्टमाय चेषुमते च ॐ नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च सवृदे च नमोऽग्र्याय च प्रथमाय च ॐ नमः आशवे चाजिराय च नमः शीघ्राय च शीभ्याय च नमः ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च ॐ नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्भाय च नमो जगन्याय च भुज्ञाय च ॐ नमः सोम्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः श्लोक्याय च वसान्याय च नमः उर्वर्याय च खल्याय च ॐ नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च शुरथाय च नमः शूराय च वभेदिने च ॐ नमो बिल्विने च कवचिने च नमो वर्मिने च वरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च ॐ नमो दृष्णवे च प्रमृषाय च नमो निषङ्गिने शेषुधिमते च नमस्तीक्ष्णेशवे चायुधिने च नमः स्वायुधाय च सुधन्वने च ॐ नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च ॐ नमः कूप्याय च वट्याय च नमो वीद्र्याय च तप्याय च नमो मेध्याय च विद्युत्याय च नमो वर्ष्याय च वर्ष्याय च ॐ नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्त्राम्राय च रुणाय च ॐ नमो ग्रेभदाय च धूरेभदाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो अरिकेशेभ्यो नमस्ताराय ॐ नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च ॐ नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कुल्याय च नमः शष्प्याय च फेन्याय च ॐ नमः सिकत्याय च प्रवाह्याय च नमः किंशलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमः इरिण्याय च प्रपथ्याय च ॐ नमो व्रज्याय च गोष्ठ्याय च नमस्तल्प्याय च गेह्याय च नमो हृदयाय च निवेश्याय च नमः काट्याय च गौहरेष्ठाय च ॐ नमः शुष्ट्याय च हरित्याय च नमः पांसव्याय च रजस्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च ॐ नमः पर्णाय च पर्णशदाय च नमः उद्गुरमानाय चाभिघ्नते च नमः अहिदते च प्रखिदते च नमः इषुकृद्भ्यो धनुष्कृद्भ्यश्च वो नमो नमो वह किरिकेभ्यो देवानां हृदयेभ्यो नमो
विचिन्वत्केभ्यो नमो विक्षिणत्केभ्यो नम आनिर्हतेभ्यः ॐ द्रापे अंधसस्पते धरिद्रनीललोहित आसां प्रजानामेषां पशूनां माभिर्मारो मोचनः किंचनाममत् ॐ इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यताशमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् ॐ या ते रुद्रशिवा तनुः शिवा विश्वाः भेषजी शिवारुतस्य भेषजी तया नो मृडजीवसे ॐ परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य धुर्मतिरघायोः अवस्तिरामगवद्भनुस्त्वनुष्वमीड्वस्तोकाय तनयाय मृड ॐ मीढुष्टमा शिवतमा शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचरापिना किं बिभ्रतागहि ॐ विकिरिद्रविलोहिता नमस्ते अस्तु भगवः यास्ते सहस्रहेतयोऽन्यमस्मिन्निवपन्तु ताः ॐ सहस्राणि सहस्रशो बाहोस्तव हेतयः तासामीशानो भगवः पराचीना मुखाकृधि ॐ असंख्याता सहस्राणि ये रुद्रा अधिभूम्यां तेषां सहस्रयोजनेव धन्वाणि तन्मसि ॐ अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि तेषां सहस्रयोजनेव धन्वाणि तन्मसि ॐ नीलग्रीवाः शितिकण्ठादिवा रुद्रा उपश्रिताः तेषां सहस्रयोजनेव धन्वानि तन्मसि ॐ नीलग्रीवाः शितिकण्ठाः शर्वा अधक्षमाचराः तेषां सहस्रयोजनेव धन्वानि तन्मसि ॐ ये वृक्षेषु शष्पिञ्जरा नीलग्रीवा विलोहिताः तेषां सहस्रयोजनेव धन्वानि तन्मसि ॐ ये भूतानामधिपतयो विशिखासः कपर्दिनः तेषां सहस्रयोजनेव धन्वानि तन्मसि ॐ ये पथां पतिरक्षय ऐलवृदा आयुर्युधः तेषां सहस्रयोजनेव धन्वानि तन्मसि ॐ ये तीर्थानि प्रचरन्ति सृकाहस्तानि शङ्गिनः तेषां सहस्रयोजनेव धन्वानि तन्मसि ॐ येऽन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् तेषां सहस्रयोजनेव धन्वानि तन्मसि ॐ या एतावन्तश्च भूयांसश्च दिशो रुद्रावितस्थिरे तेषां सहस्रयोजनेव धन्वानि तन्मसि ॐ नमोऽस्तु रुद्रेभ्यो ये दिवि येषां वर्षमिषवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीर्चीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेयं द्विष्मो यश्च नो द्वेष्टि तमेषां जम्भे दद्मः ॐ नमोऽस्तु रुद्रेभ्यो ये अन्तरिक्षे येषां वातयिषवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु तेयं द्विष्म यश्च नो द्वेष्टि तमेषां जम्भे दद्मः ॐ नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां येषामन्नमिषवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वाः
तेभ्यो नम अस्तु तेनो वन्तु तेनो मृडयन्तु तेयं दिश्मो यश्च नो द्वेष्टि तमेषां जम्भे दद्मः इति षोडशोऽध्यायः।